अस्य श्रीशनेश्वरकवचस्तोत्र महामन्त्रस्य अस्य पुरुषानुष्टुप्छन्दः श्रीशनेश्वरग्रहदेवतात्मसकुटुम्बस्य शनेश्वरकृतसमस्तपीडापरिहारद्वारा समस्तशुभफलाब्धये जपे विनियोगः ध्यानं शनेश्वराय शान्ताय सर्वाभीष्टप्रदायिने द्वासाष्टमजन्मस्थः द्वितीयस्थानमेव च तत्तल्लग्नस्य दोषाश्च सर्वान्नस्य मम प्रभो नमोऽर्कपुत्राय शनेश्वराय निहारवर्णाञ्जनवेचकाय श्रुत्वा रहस्य भवकामदस्वं फलप्रदमे भव सूर्यपुत्र रघुवंशदिख्याते राजा शरदो भवेत् चक्रवर्तिसविज्ञेयः सप्रद्युपाधिपस्तदा कृतिकां ते शनौ याते देवज्ञैः ज्ञापितो हि सः रोहिणीं भदयित्वा तु स्नेयां तिः साम्प्रतुं इत्थं सकटभेदेनासुरासुरभयङ्करं द्वासाब्दं दुर्भिक्षुं भविष्यति सुधारणं देशाश्च नगरग्रामाः भयभेदसमन्विताः भवन्ति सर्वलोकानां क्षेमेतः सनातनो यमुक्तस्ततो वाक्यं मन्त्रिभिः सहपाद्यः अनुकूलं जनं दृष्ट्वा पौर्जानपदादिकम् पप्रच्छ प्रयतो राजाभीष्टप्रमुखानुषिन् किमाधानं किमस्यास्ति ब्रुवन्तु मुनिसत्तमाः ऋषि उवाच शनैश्चरेण सकटे तस्मिन् छिन्ने कृतप्रजाः अयं योनसाध्यस्तु परमरुद्रादिभिस्तदा आदसञ्चिन्त्य मनसा सा पुरुषशपः समाधाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनो सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतस्ताप्य राजा धृतस्थितः रथेतुकाञ्जने दिव्ये सर्वरत्नविभूषिते हंसवन्ये हर्यैर्युक्ते महामेरुसमुच्छ्रिते दीप्यमानमहारत्नविचित्रमकुटोज्ज्वले विभ्राजमानस्तदाकाशे द्वितीयो भास्कर आकर्णपूर्णजापेनासोहारास्त्रं योजयेत् कृत्तिकां ते स्थित्वा पराविशत् किल रोहिणीं दृष्ट्वा धृतं चाग्रे तस्थो सभ्रुकुटे मुखे संहारास्त्रं दृष्ट्वा सुरासुरभयङ्करं स त्वातु मया सूरिः एतं वचनो ब्रवीत् पौरुषं तव राजेन्द्र वरन्ताव भयङ्करं वरं बुधिः प्रदास्यामि स्वेच्छया रघुनन्दना दशरथ उवाच प्रसादं कुरु मे सौरे वरदो मे स्थितः आज्य प्रभृति मे राष्ट्रे पीडाकार्या न कस्यचित् रोहिणीं भ्यदित्वा तु न गन्तव्यं त्वयासने सरस्सागरास्सर्वे यावच्चन्द्रार्कमेदिनी द्वासां तन्तुदुर्भिक्षो न कदाचित् भविष्यति याचन्तु मया शौर्ये नान्यदिच्छामि ते त्वहं एवमस्त्रीति सम्प्रोक्तो वरं प्रादात्तु शाश्वतं वराप्य चैव वरं राजा कृतकुच्यो भवत्तदा एवं वरन्तु सम्प्राप्य हृष्टो मासपार्थिवः रथोत्तमे धनुस्ताप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणाध्यक्षं सुपूजितुं राजा धृतस्तोत्रं सौरेर्मधाकरोत् नमः कृष्णाय नीलाय श्रीखण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मां सदेहाय दीर्घश्रुतिजडाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुधार्ताय निचतृप्ताय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमो दीर्घाय शुष्काय कालदंश्च नमोऽस्तुते नमस्ते घोरूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तुते सूर्यपुत्र नमस्तेस्तु भास्वरो भेदायने अधोदृष्टे नमस्तेस्तु संवत्कर नमोऽस्तुते नमो मन्दगते तुभ्यो निशुभाय नमो नमः तुलसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेस्तु काश्यपात्मदसूनवे तुष्टो ददासि राज्यं त्वं क्रुद्धो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोर्गाः त्वया लोहितास्तेऽपि दैन्यमासुरयन्ति ते भ्रमशिक्रोयमस्येवा मुनयः सप्ततारकाः राजद्भ्रष्टा पतन्ति तव दृष्ट्वा अवलोकिताः त्वयावलोकितास्तेऽपि नाशयान्ति समूलतः प्रसादं कुरु मे सौरे प्रणत्वा हि त्वमध्यतः एवं स्तुतस्तदा सौरी ग्रहराजो महाबलः अब्रवीत् सौरिर्वाक्यो सोमासुभास्करिः प्रीतोऽस्मि तव राजेन्द्र स्तोत्रेणानेन सम्प्रति आदेयं वानरं तुभ्यो प्रीतोऽहं प्रणदामि ते त्वया कृतं तुमस्तोत्रं यः पठेदमानवः त्वया कृतं तुमस्तोत्रं यः पठेदमानवः एककालं द्विकालं वा पीडां मुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मस्थानगतोऽपि वा यः पुमां श्रद्धया युक्तः शुचिस्नात्वा समाहितः समीपत्रे समभ्यच्य प्रतिमां लोमजामां माशोदनं च तिलैर्मिश्रं दद्याल्लोहं च दक्षिणां कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजाते मध्यनेषु विशेषेण स्तोत्रेणानेन पूजयेत् पूजित्वा जपे स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचारे जन्मलग्ने वा द्वासां तद्ददासु च रक्षामि सतो तस्य पीडाभून्यग्रहेषु च अनेनैव प्रकारेण पीडामुक्तो जगद्भवेत् वरद्वयं प्राप्य राजा धृतस्थितः मेने कृतार्थमात्मानो सम्यक् स्तुत्वा शनेश्वरो कोणशनेश्वरो मन्दः छाया हृदयनन्दनः मार्ताण्डजस्तदा सूरी पातङ्गी ग्रहनायकः अब्राह्मणक्रूरकर्मा नीलवस्त्रां जनज्युतिः कृष्णो धर्मार्यस्यान्तः शुष्कोदरवरप्रदः षोडशैतानि नामानि यपडे च दिने दिने विश्वस्तोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिस्नात्वामिताहारो जितेन्द्रियः तद्वन्नः कुसुमैर्युक्तो सर्वाङ्गं द्वेषत्तमः पूजित्वान्नपाना
शताब्जेः स्तोत्रं यः प्रेतः पठेत् पुत्रकामो लभेत् पुत्रो धनकामो धनं लभेत् राज्यकामो लभेत् राज्यो जयाद्देव विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रीमाप्नुयात् यज्जदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितान्यपि कर्माणि ददाति च न संशयः चैनात्वभ्यनुज्ञातः स्वस्थान भगवन्नृपः स्वस्थानो संगतो गत्वा प्राप्तकामो भवत्तदा इति हेमाद्रे दशरथेन कृतो शनेश्वरस्तोत्रो समाप्तो अनेन मया कृतेन श्रीशनेश्वरस्तोत्रपारायण जपेन श्रीशनेश्वरग्रहः सुप्रीतः सुप्रसन्नो वरदो भवतु श्रीशनेश्वरग्रहः चरणसमर्पितोऽस्तु।